विपञ्चा गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने ततीयैर्माधुर्यैरपलपिततन्त्रीकलरवां निजां वीणां वाणी निचुलयति चोळेन निभृतम् कराग्रेणास्पृष्टं तुहिनगिरिनावत्सलतया गिरीशेनोदस्तं मुहुरधरपानाकुलतया करग्राह्यं शम्भोर्मुखमुकुरहृन्तं गिरिसुते कथङ्कारं भ्रूमः स्तव चुबकमौपम्यरहितम् भुजाश्लेषान्नित्यं पुरदमयितुः कण्टकवती तव ग्रीवा दत्ते मुखकमलनालश्रियमियं स्वतःश्वेताकाला गुरुबहुलजम्बालमलिना मृणालीलालित्यं वहति यदधोहारलतिका गले रेखास्तिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानद्धा प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुररागाखरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमान युवते मृणालीमृद्वीनां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिजभवस्तौति वदनैः नखेभ्यः सन्त्रश्यन् प्रथममथनानन्दकरिपो चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया